देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्न्याय पठन्नरे न च विघ्नमयस्तस्य सर्वसिद्धिकरो प्रभु विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्भासं फलं लभेत् सौवेत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्य ब्राह्मणेभ्यश्च लिखित्वायु समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकटनाशकं गणपति स्तोत्रं सम्पूर्णम्। थैंक यू।